यामि साज्जञ्जवरद संयुक्तं वह्निणां योजितं मया दीपं गृहाण देवेश त्रैलोक्यतिमिरापह दीपं दर्शयामि धूपदीपान्दे उपहारनैवेद्यं निवेदयामि। चतुष्कोणमण्डलं कृत्वा तदुपरि नैवेद्यपात्रं निधाय गायत्रीमन्त्रेण पात्रान् संप्रोक्ष धेनवाः अमृतीकृत्य सत्यन्त्वरतेन परिषिञ्चामि। ॐ प्राणायो स्वाहा, ॐ अपानायो स्वाहा, ॐ व्यानायो स्वाहा, ॐ उदानायो स्वाहा, ॐ समानायो स्वाहा, ॐ ब्रह्मणे नमः। नैवेद्यमध्ये पानीयं समर्पयामि, पुनर्नैवेद्यं निवेदयामि। ॐ प्राणायो स्वाहा, ॐ अपानायो स्वाहा, ॐ व्यानायो स्वाहा, ॐ उदानायो स्वाहा, ॐ समानायो स्वाहा, ॐ ब्रह्मणे नमः। नैवेद्यं समर्पयामि, हस्तप्रक्षालनं समर्पयामि, मुखप्रक्षालनं समर्पयामि, करोद्वर्तनार्थे चन्दनं समर्पयामि। सद्गुरु साईनाथ देवताभ्यो नमः। अथ मङ्गलारार्तिक्यदीपं दर्शयामि। शिरडीमाझे पंढरपूर साई बाबा रमावर, बाबा रमावर साई बाबा रमावर, शुद्ध भक्ती चंद्रभागा भाव पुंडलिक जागा, पुंडलिक जागा भाव पुंडलिक जागा, याहु याहु अवघे जन करू।